श्रीमते रामानुजाय नमः। श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। ಪಾದುಕ ಸಹಸ್ರದಲ್ಲಿ ಸಮರ್ಪಣ ಪದ್ಧತಿ 110ನೇ ಶ್ಲೋಕ ಅದು. ಅಲ್ಲಿಂದ 120, ಆ 10 ಶ್ಲೋಕಗಳನ್ನ ಒಟ್ಟಿಗೆ ಎಲ್ಲರೂ ಹೇಳುವಂತದ್ದು. ಆಮೇಲೆ ಪ್ರತಿ ಪ್ರಸ್ಥಾನ ಪದ್ಧತಿ ಒಂದ್ ಸಲಿ ಆಗಿದೆ. ನೆಕ್ಸ್ಟ್ ಅದನ್ನ ಹೇಳೋಣ. ಏನಾದ್ರು ಸಂದೇಹಗಳಿದೆಯಾ ಯಾವ್ಯಾರು? ಸೊ ಇವಾಗ ಸಮರ್ಪಣ ಪದ್ಧತಿ ನಾಲ್ಕನೇದು. ಆ ನಾಲ್ಕನೇ ಪದ್ಧತಿನಲ್ಲಿ 111ನೇ ಶ್ಲೋಕ. ವಾಚ್ಯೇ ಗರೀಯಸಿ ಪಿತುರ್ವಿಹಿತೇಪ್ಯತೃಪ್ತ್ಯಾ ಮಾತುರ್ಮನೋರಥಂ ಅಶೇಷಮವಂದ್ಯಯಿಷ್ಯನ್ ಮನ್ಯೇ ತಥಾ ರಘುಪತಿಃ ಭರತಸ್ಯ ತೇನೆ ಮಾತಸ್ತ್ವಯೈವ ಮಣಿಮೌಲಿ ನಿವೇಶ ಲಕ್ಷ್ಮೀಂ ಪದಾಂಬುಜಾದ್ವಿಗುಳಿತಾಂ ಪರಮಸ್ಯ ಪುಂಸಃ ತ್ವಾಮಾದರೇಣ ವಿನಿವೇಶ್ಯ ಜಟಾಕಲಾಪೇ ಅಂಗೀಚಕಾರ ಭರತೋ ಮಣಿಪಾದರಕ್ಷೇ ಗಂಗಾಧಿರೂಢ ಶಿರಸೋ ಗಿರಿಶಸ್ಯ ಕಾಂತಿಂ ಅವಿಕಲಮಧಿಕರ್ತುಂ ರಕ್ಷಣೆ ಸಪ್ತಲೋಕ್ಯಾಃ ರಘುಪತಿ ಚರಣೇನನ್ಯಸ್ತ ದಿವ್ಯಾನುಭಾವಾಂ ಅಭಜತ ಭರತಸ್ತ್ವಾಂ ಮಂಜಸಾ ಪಾದರಕ್ಷೇ ಮಣಿಮಕುಟ ನಿವೇಶ ತ್ಯಾಗಧನ್ಯೇನ ಮೂರ್ಧ್ನಾ ಇಯಮವಿಕಲ ಯೋಗಕ್ಷೇಮ ಸಿದ್ಧ್ಯೈ ಪ್ರಜಾನಾಂ ಅಲಮಿತಿ ಭರತೇನ ಪ್ರಾರ್ಥಿತಾಂ ಆದರೇಣ ರಘುಪತಿರಧಿರೋಹನ್ನಪ್ಯಶಿಂಚಿತ್ ಸ್ವಯಂ ತ್ವಾಂ ಚರಣನಖಮಣೀನಾಂ ಚಂದ್ರಿಕಾ ನಿರ್ଝರೇಣ ಪ್ರಣಯಿನಿ ಪದಪದ್ಮೇ ಗಾಢಮಶ್ಲಿಷ್ಯತಿ ತ್ವಾಂ ವಿಧಿಸುತ ಕಥಿತಂ ತದ್ವೈಭವಂ ತೇ ವಿದಂತಃ ಅನುದಿನಂ ಋಷಯಸ್ತ್ವಾಂ ಅರ್ಚಯಂತ್ಯಜ್ಞಗಾರೇ ರಘುಪತಿ ಪದರಕ್ಷೇ ರಾಮಗಿರ್ಯಾಶ್ರಮಸ್ತಾಃ ನಿಯತಮಧಿರುರೋಹ ತ್ವಾಮನಾಧೇಯ ಶಕ್ತಿಂ ನಿಜ ಚರಣ ಸರೋಜೇ ಶಕ್ತಿಮಾಧಾತು ಕಾಮಃ ಸಕಥಮಿತರಥಾ ತ್ವಾಂ ಯಸ್ಯ ರಾಮೋ ವಿಚಕ್ರೇ ದೃಶದುಪಚಿತ ಭೂಮೌ ದಂಡಕಾರಣ್ಯ ಭಾಗೇ ರಘುಪತಿ ಪದ ಪದ್ಮಾತ್ ರತ್ನಪೀಠೇ ನಿವೇಷ್ಟುಂ ಭರತ ಶಿರಸಿ ಲಗ್ನಾಂ ಪ್ರೇಕ್ಷ್ಯ ಪಾದಾವನಿತ್ವಾಂ ಪರಿಣತ ಪುರುಷಾರ್ಥಃ ಪೌರವರ್ಗಸ್ತ್ವಯಂ ತೇ ವಿಧಿಮಭಜತ ಸರ್ವೋ ವಂದಿ ವೈತಾಳಿಕಾನಾಂ ಅನನ್ಯರಾಜನ್ಯ ನಿದೇಶ ನಿಷ್ಠಾಂ ಚಕಾರ ಪೃಥ್ವೀಂ ಚತುರರ್ಣವಾಂತಾಂ ಭ್ರಾತುರ್ಯಿಯಾಸೋ ಭರತಸ್ತದಾ ತ್ವಾಂ ಮೂರ್ಧಾವನ್ಮೂರ್ತಿಮತೀಮಿವಾಜ್ಞಾಂ ಯದ್ಭ್ರಾತ್ರೆ ಭರತಾಯ ರಂಗಪತಿನ ರಾಮತ್ವಮಾತಸ್ತುಷಾಂ ನಿತ್ಯೋಪಾಸ್ಯ ನಿಜಾಂಗ್ರಿ ನಿಷ್ಕ್ರಿಯತಯಾ ನಿಶ್ಚಿತ್ಯ ವಿಶ್ರಾಣಿತಂ ಯೋಗಕ್ಷೇಮವಹಂ ಸಮಸ್ತ ಜಗತಾಂ ಯದ್ಗೀಯತೆ ಯೋಗಿಭಿಃ ಆದತ್ರಾಣಮಿದಂ ಮಿತಂಚ ಪತಕಾತ್ ಕಥಾಂ ಅಹ್ನಾಯ ಮೇ ನಿಹ್ನುತಾಂ ಭರತಸ್ಯೈವ ಮಮಾಪಿ ಪ್ರಶ್ರಮಿತ ವಿಶ್ವಾಪವಾದ ದುರ್ಜಾತ ಶೇಷೇವ ಶಿರಸಿ ನಿತ್ಯಂ ವಿಹರತು ರಘುವೀರ ಪಾದುಕೆ ಭವತಿ. ಇತಿ ಸಮರ್ಪಣ ಪದ್ಧತಿ ಶ್ರೀ ರಂಗನಾಥ ದಿವ್ಯ ಚರಣಾರವಿಂದಯೋಃ ಸಮರ್ಪಯಾಮಿ. ಶ್ರೀ ರಂಗನಾಥ ದಿವ್ಯಮಣಿ ಪಾದುಕಾಭ್ಯಾಂ ನಮಃ. ಅಥ ಪಂಚಮಃ ಪ್ರತಿಪ್ರಸ್ಥಾನ ಪದ್ಧತಿ ಶ್ರೀ ರಂಗನಾಥ ದಿವ್ಯಮಣಿ ಪಾದುಕಾಭ್ಯಾಂ ನಮಃ. ಪ್ರಶಸ್ತೆ ರಾಮಪಾದಾಂ ಪಾದುಕೆ ಪರ್ಯುಪಾಸ್ಮಹೇ. ಪ್ರಶಸ್ತೆ ರಾಮಪಾದಾಭ್ಯಾಂ ಪಾದುಕೆ ಪರ್ಯುಪಾಸ್ಮಹೇ. ಪ್ರಶಸ್ತೆ ಒಂದ್ ನಿಮಿಷ. ಹೇಳಿ. ನರಸಿಂಹಪ್ರಸಾದ್, ಒಂದ್ ನಿಮಿಷ. ಈಗ ನಿನ್ನೆ ದಿವಸ ಈಗ ಒಂದೊಂದ್ ಸೆಂಟೆನ್ಸ್ ಹೇಳಿದ್ದೆ, ಎರಡು ಸೆಂಟೆನ್ಸ್ ನಾ ಪೂರ ಮಾಡ್ತೀನಿ, ಆಮೇಲೆ ಹೇಳಿ. ಆಮೇಲೆ. ಸರಿ ಬಾಬು. ಹಾ. ಪ್ರಶಸ್ತೆ ರಾಮಪಾದಾಭ್ಯಾಂ ಪಾದುಕೆ ಪರ್ಯುಪಾಸ್ಮಹೆ ಆನೃಶಂಸ್ಯಂ ಯಯೋರಾಸೀತ್ ಆಶ್ರಿತೇಶ್ವನಮಗ್ರಹಂ. प्रशस्ते रामपादाभ्यां पादुके पर्युपास्महे आनृशस्यं ययोरासीत् आश्रितेष्वनवग्रहम्। प्रशस्ते रामपादाभ्यां पादुके पर्युपास्महे आनृशंस्यं ययोरासीत् आश्रितेष्वनवग्रहम्। ಶ್ರೀವತ್ಸ ಅವರು. ಇಲ್ಲ, ಸಾಕು, ಟೈಮ್ ಜಾಸ್ತಿ ಆಗ್ಬಿಡುತ್ತೆ. ಇಲ್ಲ, ಶ್ರೀವತ್ಸ ಒಂದು 10 ಹೇಳಿ, ನರಸಿಂಹ ಪ್ರಸಾದ್ ಒಂದು 10 ಹೇಳಿ, ಆ ತರ ಚೇಂಜ್ ಮಾಡ್ಕೊಂಡ್ರೆ ಆಯ್ತು. ನೀವು ಅಲ್ಲೇ. ಸರಿ. ಸೋದರ ಪ್ರಣಯ ಖಂಡನ ಸೈರಿಣ ಪದೇನ ಕಿಮನೇನ ಮೇ ವನಮಿಹ ವನಾದಿಚ್ಛತ. ಭೃಶಾತುರ ಸಹೋದರ ಪ್ರಣಯ ಖಂಡನ ಸ್ವೈರಿಣ ಪದೇನ ಕಿಮನೇನ ಮೇ ವನಮಿಹಾವನಾದಿಚ್ಛತ. भृशातुर सहोदर प्रणय खण्डन स्वैरिण पदेन किमनेन मे वनमिहावनादिच्छता। ಇತೀವ ಪರಿಹಾಯ ತನ್ನಿವ ವೃತೆ ಸ್ವಯಂ ಯತ್ ಪುರಾ ಪದತ್ರಮಿದಮಾದ್ರಿಯೇ ಧೃತ ಜಗತ್ರಯಂ ರಂಗಿಣ. इतीव परिहाय तन्निव वृते स्वयं यत्पुरा पदत्रमिदमाद्रिये धृतजगत्त्रयं रङ्गिणः। इतीव परिहाय तन्निव वृते स्वयं यत्पुरा पदत्रमिदमाद्रिये द्रुतजगत्त्रयं रङ्गिणः। ದಶವದನ ವಿನಾಶಂ ವಂಚದೋ ಯಸ್ಯ ಚಕ್ರೇ ದಶರಥಮನಘೋಕ್ತಿಂ ದಂಡಕಾರಣ್ಯ ಯಾತ್ರಾ. दशवदन विनाशं वाञ्छतो यस्य चक्रे दशरथमनघोक्तिं दण्डकारण्ययात्रा। दशवदन विनाशं वाञ्छतो यस्य चक्रे दशरथमनघोक्तिं दण्डकारण्ययात्रा। ಸ ಚ ಭರತ ವಿಮರ್ದೆ ಸತ್ಯಸಂಧಸ್ತ್ವಯಾಸೀತ್ ರಘುಪತಿ ಪದ ರಕ್ಷೆ ರಾಜಧಾನೀಂ ಪ್ರಯಾಂತ್ಯಾ. स च भरत विमर्दे सत्यसन्धस्त्वयासीत् रघुपतिपदरक्षे राजधानीं प्रयान्त्या। स च भरत विमर्दे सत्यसन्धत्वयासीत् रघुपतिपदरक्षे राजधानीं प्रयान्त्या। ಅಭ್ಯುಪೇತ ವಿನಿವೃತ್ತಿ ಸಾಹಸ ದೇವಿ ರಂಗಪತಿ ರತ್ನ ಪಾದುಕೆ. अभ्युपेत विनिवृत्ति साहस देवि रङ्गपतिरत्नपादुके। अभ्युपेत विनिवृत्ति साहसा देवि रङ्गपतिरत्नपादुके। ಅತ್ಯಶೇತ ಭವತಿ ಮಹೀಯಸ ತಾರತಂತ್ಯ ವಿಭವೇನ ಮೈಥಿಲೀಂ. अत्यशेत भवती महीयसा पारतन्त्र्य विभवेन मैथिलीम्। अत्यशेत भवति महीयसा पारतन्त्र्यविभवेन मैथिलीम्। ಅವ್ಯಾಹತಾಂ ರಘುಪತೇರ್ವಹತ ಪ್ರತಿಜ್ಞಾಂ ಹಂಸಾದಿರೋಹಣ ರಸೇ ವಿಹತೆ ಧರಣ್ಯಾಃ. अव्याहतं रघुपतेर्वहत प्रतिज्ञाम् हंसादिरोहणरसे विहते धरण्याः। अव्याहतां रघुपतेर्वहत प्रतिज्ञाम् हंसाधिरोहणरसे विहते धरण्याः। ಪ್ರಾದಾನ್ನಿವೃತ್ಯ ಭವತಿ ಮಣಿಪಾದರಕ್ಷೆ ಸ್ಪರ್ಶಂ ಪದೇನ ವಿಗತವ್ಯವಧಾನ ಖೇದಂ. प्रादान्निवृत्य भवती मणिपादरक्षे स्पर्शं पदेन विगतव्यवधानखेदम्। प्रादान्निवृत्य भवति मणिपादरक्षे स्पर्शं पदेन विगता व्यवधानखेदम्। ಮಂತ್ರಾಭಿಷೇಕ ವಿರಹಾತ್ ಭಜತಾಂ ವಿಶುದ್ಧಿಂ ಸಂಸ್ಕಾರ ವರ್ಜನವಶಾತ್ ಅಭಿಸಂಸ್ಕೃತೇನ. मन्त्राभिषेकविरहात् भजता विशुद्धिम् संस्कारवर्जनवशात् अभिसंस्कृतेन। मन्त्राभिषेकविरहात् भजता विशुद्धिम्। संस्कारवर्जनवशात् अभिसंस्कृतेन। मूर्ध्ना निनाय भरतो मणिपादुके त्वः रामाज्ञया ರಾಮಾಜ್ಞಾಯ ಇಲ್ಲ ರಾಮಾಜ್ಞಯ ವಿನಿಹತಾಮಿವ ರಾಜ್ಯಲಕ್ಷ್ಮೀಃ। मूर्धानिनाय भरतो मणिपादुके त्वाम् रामाज्ञया विनिहतामिव राज्यलक्ष्मीम्। मूर्ध्नानिनाय भरतो मणिपादुके त्वाम् रामाज्ञया विनिहितामिव राज्यलक्ष्मीम्। रक्षार्थमस्य जगतो मणिपादरक्षे रामस्य पादकमलं समये त्यजन्त्याः। रक्षार्थमस्य जगतो मणिपादरक्षे रामस्य पादकलं कमलं समये त्यजन्त्याः। यजन्त्याः। रक्षार्थमस्य जगतो मणिपादरक्षे रामस्य पादकमलं समये त्यजन्त्याः। किं दुष्करं तव विभूतिपरिग्रहो वा किं वा विदेहदुहितकृपणा दशासः। किं दुष्करं तव विभूतिपरिग्रहो वा किं वा विदेहदुहितकृपणा दशासा। किं दुष्करं तव विभूतिपरिग्रहो वा किं वा विदेहदुहितकृपणा दशासा। सीतासखस्य सहसा चरणारविन्दात् भक्त्या न ते कृतपदा भरतोत्तमाङ्गी। सीतासखस्य सहसा चरणारविन्दात् भक्त्या न ते कृतपदा भरतोत्तमाङ्गे। सीतासखस्य सहसा चरणारविन्दात् भक्त्या न ते कृतपदा भरतोत्तमाङ्गे। आरुह्य नागमभितो भवती वितेने मायूरचामरभरं मणिरश्मिजालैः। आरुह्य नागमभितो भवती वितेने मायूरचामरभरं मणिरश्मिजालैः। आरुह्य नागमभितो भवती वितेने मायूरचामरभरं मणिरश्मिजालैः। मूर्ध्ना मुकुन्दपदरक्षिणि बिभ्रतस्त्वाम् आविर्मदस्य रघुवीरमदावलस्य। मूर्ध्ना मुकुन्दपदरक्षिणि बिभ्रतस्त्वाम् आविर्मदस्य रघुवीरमदावलस्य। मूर्ध्ना मुकुन्दपदरक्षिणि बिभ्रतस्त्वाम् आविर्मदस्य रघुवीरमदावलस्य। आमोदिभिः सपदि दानजलप्रवाहैः लेभे चिरात् वसुमती रुचिरं विलेपम्। आमोदिभिः सपदि दानजलप्रवाहैः लेभे चिरात् वसुमती रुचिरं विलेपम्। आमोदिभिः सपदि दानजलप्रवाहैः लेभे चिरात् वसुमती रुचिरं विलेपम्। आशाः प्रसादयितुमम्ब तदा भवत्यां दैवादकाण्डशरदीव समुत्थितायाम्। आशा प्रसादयितुमम्ब तदा भवत्यां दैवादकाण्डशरदीव समुत्थितायाम्। आशा प्रसादयितुमम्ब तदा भवत्यां दैवादकाण्डशरदीव समुत्थितायाम्। स्तोकावशेषसलिलाः सहसा बभूवुः साकेतयौवत विलोचनवारिवाहाः। स्तोकावशेषसलिलाः सहसा बभूवुः साकेतयौवत विलोचनवारिवाहाः। स्तोकावशेषसलिलाः सहसा बभूवुः ಸಾಕೇತಯೌವತ ವಿಲೋಚನ ವಾರಿವಾಹಾಃ. ನರಸಿಂಹ ಪ್ರಸಾದ್ ಇನ್ನು 10 ಅವ್ರು ಹೇಳಿ. ಅವ್ರು ಹೇಳಿ ಮಮ್ಮ, ಶ್ರೀವತ್ಸ ಮಮ್ಮ ಹೇಳಿ. ನಿಮ್ಗೊಂದು ಬ್ರೇಕ್ ಸಿಗ್ದಂಗ ಆಗತ್ತೆ. ಶ್ರೀವತ್ಸ ನೆಕ್ಸ್ಟ್. अन्ते वसन्न चरमस्य कवेः स योगी वन्यान् प्रगृह्य विविधान् उपदा विशेषान्। अन्ते वसन्न चरमस्य कवेः स योगी वन्यान् प्रगृह्य विविधान् उपदा विशेषान्। अन्ते वसन्न चरमस्य कवेः स योगी वन्यान् प्रगृह्य विविधान् उपदा विशेषान्। आतस्तुषीं रघुकुलोचितमौपवाक्यं प्रत्युज्जगाम भवतीं भरतोपनीताम्। आधस्तुषीं रघुकुलोचितमौपवाह्यम् प्रत्युज्जगाम भवतीं भरतोपनीताम्। आतस्तुषीं रघुकुलोचितमुपवाक्यं प्रत्युज्जगाम भवतीं भरतोपनीताम्। मातस्त्वदागमनमङ्गलदर्शिनीनां साकेतपक्ष्मलदृशां चटुलक्षिभृङ्गैः। मातस्त्वदागमनमङ्गलदर्शनीनां मातस्त्वदागमनमङ्गलदर्शिनीनां साकेतपक्ष्मलदृशां चटुलाक्षिभृङ्गैः। मातस्त्वदागमनमङ्गलदर्शिनीनां साकेतपक्ष्मलदृशां चटुलाक्षिभृङ्गैः। जातानि तत्र सहसा मणिपादरक्षे वातायनानि वदनैः शतपत्रितानि। जातानि तत्र सहसा मणिपादरक्षे वातायनानि वदनैः शतपत्रितानि। जातानि तत्र सहसा मणिपादरक्षे वातायनानि वदनैः शतपत्रितानि। साकेतसिंनि भवति मणिपादरक्षे माङ्गल्यलाजनिकरैरवकीर्यमाणा। साकेतसीम्नि भवति मणिपादरक्षे माङ्गल्यलाजनिकरैरवकीर्यमाणा। साकेतसीम्नि भवति मणिपादरक्षे माङ्गल्यराजनिकरैरवकीर्यमाणा। कीर्तिः स्वयंवरपतेः भरतस्य काले वैवाहिकी जननि वह्निशिखेव रेजे। कीर्तिः स्वयंवरपतेः भरतस्य काले वैवाहिकी जननि वह्निशिखेव रेजे। कीर्तिः स्वयंवरपतेर्भरतस्य काले वैवाहिकी जननि वह्निशिखेव रेजे। छत्रेन्दुमण्डलवती मणिपादुके त्वं व्याधूतचामरकलापशरप्रसूना। छत्रेन्द्रमण्डलवती मणिपादुके त्वं व्याधूतचामरकलापशरप्रसूना। छत्रेन्द्रमण्डलवती मणिपादुके त्वं व्याधूतचामरकलापशरप्रसूना। सद्यो बभूविथ समग्रविकासहेतुः साकेतपौरवनिता नयनोत्पलानाम्। सद्यो बभूविथ समग्रविकासहेतुः साकेतपौरवनिता नयनोत्पलानाम्। सद्यो बभूविथ समग्रविकासहेतुः साकेतपौरवनिता नयनोत्पलानाम्। प्रैक्षन्त वक्त्रैर्मणिपादरक्षे शत्रुञ्जयं शैलमिवाधिरूढाम्। प्रैक्षन्त वक्त्रैर्मणिपादरक्षे शत्रुञ्जयं शैलमिवाधिरूढाम्। प्रैक्षन्त वक्त्रैर्मणिपादरक्षे शत्रुञ्जयं शैलमिवाधिरूढाम्। रामाभिधानप्रतिपन्नहर्षैः उत्तानितैरुत्तरकोसलास्त्वाम्। रामाभिधानप्रतिपन्नहर्षैः। उत्तानितैरुत्तरकोसलास्त्वासलास्त्वाम् रामाभिधानप्रतिपन्नहर्षैः उत्तानितैरुत्तरकोसलास्त्वाम् द्रष्टुं तदा राघवपादरक्षे सीतामिव त्वां विनिवर्तमानः। द्रष्टुं तदा राघवपादरक्षे सीतामिव त्वां विनवर्तमानाम्। द्रष्टुं तदा राघवपादरक्षे सीतामिव त्वां विनिवर्तमानाम्। आसन् अयोध्यापुरसुन्दरीणाम् औत्सुक्यलोलानि विलोचनानि। आसन् अयोध्यापुरसुन्दरीणाम् औत्सुक्यलोलानि विलोचनानि। आसन् अयोध्यापुरसुन्दरीणाम् औत्सुक्यलोलानि विलोचनानि। आस्थाय तत्र स्फुटबिन्दुनादं स्तम्भे रमं तादृशसन्निवेशम्। आस्थाय तत्र स्फुटबिन्दुनादम् स्तम्भे रमं तादृशसन्निवेशम्। आस्थाय तत्र स्फुटिबिन्दुनादं स्तम्भे रमं तादृशसन्निवेशम्। अदर्शयस्त्वं पुरमध्यभागे पदावनि त्वत्प्रणवाश्रयत्वम्। अदर्शयस्त्वं पुरमध्यभागे पादावनि त्वत्प्रणवाश्रयत्वम्। अदर्शयस्त्वं पुरमध्यभागे पादावने त्वत्प्रणवाश्रयत्वम्। तत्प्रणवाश्रयत्वम्। तत्प्रणवाश्रयत्वम्। त्वत् प्रणव आश्रय त्वत् त्वत् प्रणव। दशग्रीवस्तम्भे रमदळन दुर्दान्तहृदये विहारस्वाच्छन्द्यात् विशति रघुसिंहे वनभुवम्। दशग्रीवस्तम्भे रमदळन दुर्दान्तहृदये विहारस्वाच्छन्द्यात् विशति रघुसिंहे वनभुवम्। दशग्रीवस्तम्भे रमदळन दुर्दान्तहृदये विहारस्वाच्छन्द्यात् विशति रघुसिंहे वनुभुवम्। स्ववात्सल्यक्रोडीकृत भरतशापेव भवति निराबाधां पादावनि न विजहौ कोसलगुहा। स्ववात्सल्यक्रोढीकृत भरतशापेव भवति निराबाधां पादावनि न विजहौ कोसलगुहाम्। स्ववात्सल्यक्रोढीकृत भरतशापेव भवति निराबाधां पादावनि न निजहौ कोसलगुहाम्। कैकेयी वरदान दुर्दिन निरालोकस्य लोकस्य यत् प्राणार्थं भरतेन भव्यमनसा साकेतमानीयत। कैकेयी वरदान दुर्दिन निरालोकस्य लोकस्य यत् त्राणार्थं भरतेन भव्यमनसा साकेतमानीयत। कैकेयी वरदान दुर्दिन निरालोक वरदान ಇಲ್ಲ वरदान दुर्दिन। कैकेयी वरदान दुर्दिन निरालोकस्य लोकस्य यत् त्राणार्थं भरतेन भव्यमनसा साकेतमानीयत। रामत्यागसहैरसह्यविरहं रङ्गक्षितीन्द्रस्य तत् पादत्राणमनन्यतन्त्रपणितेरापीडमीडीमही। रामत्यागसहैरसह्यविरहं रङ्गक्षतीन्द्रस्य तत् पादत्राणम् अनन्यतन्त्रपणितेः आपीडमीडीमही। रामत्यागसहैरसह्यविरहं रङ्गक्षितीन्द्रस्य तत् पादत्राणमनन्यतन्त्रफणिते आपीडमीडीमहि। समुपस्थिते प्रदोषे सहसा विनिवृत्य चित्रकूटवनात् अभजत पुनर्जनपदं वत्सं धेनुरिव पादुके भवति। समुपस्थिते प्रदोषे सहसा विनिवृत्त चित्रकूटवनात् अभजत पुनर्जनपदं वत्सं धेनुरिव पादुके भवति। समुपस्थिते प्रदोषे सहसा विनिवृत्य चित्रकूटवनात् अभजत पुनर्जनपदं वत्सं धेनुरिव पादुके भवति। इति प्रस्थान पद्धति श्री रंगनाथ दिव्य चरणारविन्दयोः समर्पयामि। श्री रंगनाथ दिव्यमणिपादुकाभ्यां नमः। अथ अधिकार परिग्रह पद्धतिः। श्री रंगनाथ दिव्यमणिपादुकाभ्यां नमः। श्री रंगनाथ मणिपादुकाभ्यां नमः। अधिष्ठे पादुके सा मे यस्याः साकेतवासिभिः। अधिष्ठे पादुके सा मे यस्याः साकेतवासिभिः। अधिष्ठे पादुका सा मे यस्याः साकेतवासिभिः। अन्वय व्यतिरेकाभ्याम् अन्वमीयत वैभवम्। अन्वय व्यतिरेकाभ्याम् अन्वमीयत वैभवम्। अन्वय व्यतिरेकाभ्याम् अन्वमीयत वैभवम्। मोचितस्थिरचरानयत्नतः। मोचितस्थिरचरान् अयत्नतः। मोचितस्थिरचरान् अयत्नतः। कोसलान् जनपदान् उपास्महे। कोसलान् जनपदान् उपास्महे। कोसलान् जनपदान् उपास्महे। येषु कांश्चन बभूव वत्सरान्। येषु कांश्चन बभूव वत्सरान्। येषु कांश्चन बभूव वत्सरान्। दैवतं धनुज वैरिपादुका। दैवतं धनुज वैरिपादुका। दैवतं धनुज वैरिपादुका। साम्राज्य संपदिव दास जनोचिता त्वम्। साम्राज्य संपदिव दास जनोचिता त्वम्। साम्राज्य संपदिव दास जनोचिता त्वम्। रामेण सत्यवचसा भरताय दत्ता। रामेण सत्यवचसा भरताय दत्ता। रामेण सत्यवचसा भरताय दत्ता। सत्वां निवेश्य चरणावनि भद्रपीठे। सत्वां निवेश्य चरणावनि भद्रपीठे। सत्वां निवेश्य चरणावनि भद्रपीठे। पृथ्वीं बुभोज बुभुजे च यशो विभूतिं। पृथ्वीं बुभोज बुभुजे च यशो विभूतिं। पृथ्वीं बुभोज बुभुजे च ಯಶೋ ವಿಭೂತಿಂ. ಬಭುಜೆ ಅಂತಿದ್ರೆ ಬುಭುಜೆ ಮಾಡ್ಕೊಳ್ಳಿ, ಬಾಕೊಂಬು ಬು. ಬುಭೋಜ ಬುಭುಜೆ ಚ ಯಶೋ ವಿಭೂತಿಂ. ಮುಂದೆ ಭೋಗಾನನನ್ಯ ಮನಸಾಂ ಮಣಿಪಾದುಕೆ ತ್ವಂ. ಭೋಗಾನನನ್ಯ ಮನಸಾಂ ಮಣಿಪಾದುಕೆ ತ್ವಂ. ಭೋಗಾನ್ ಅನನ್ಯ ಮನಸಾಂ ಮಣಿಪಾದುಕೆ ತ್ವಂ. ಪುಷ್ಣಾಸಿ ಹಂತ ಭಜತಾಂ ಅನುಷಂಗ ಸಿದ್ಧಾನ್. ಪುಷ್ಣಾಸಿ ಹಂತ ಭಜತಾಂ ಅನುಷಂಗ ಸಿದ್ಧಾನ್. ಪುಷ್ಣಾಸಿ ಹಂತ ಭಜತಾಂ ಅನುಷಂಗ ಸಿದ್ಧಾನ್. ತೇನೈವ ನೂನಮಭವತ್ ಭರತಸ್ಯ ಸಾಧೋಃ. ತೇನೈವ ನೂನಮಭವತ್ ಭರತಸ್ಯ ಸಾಧೋಃ. तेनैव नूनमभवद् भरतस्य साधोः। अप्रार्थितं तदिह राज्यमवर्जनीयम्। अप्रार्थितं तदिह राज्यमवर्जनीयम्। अप्रार्थितं तदिह राज्यमवर्जनीयम्। रामप्रयाणजनितं व्यपनीय शोकम्। रामप्रयाणजनितं व्यपनीय शोकम्। रामप्रयाणजनितं व्यपनीय शोकम्। रत्नासने स्थितवती मणिपादरक्षे। रत्नासने स्थितवती मणिपादरक्षे। रत्नासने स्थितवती मणिपादरक्षे। पृथ्वीं निजेन यशसा विहितोत्तरीयाम्। पृथ्वीं निजेन यशसा विहितोत्तरीयाम्। पृथ्वीं निजेन यशसा विहितोत्तरीयाम्। एकातपत्रतिलकां भवती वितेने। एकातपत्रतिलकां भवती वितेने। एकातपत्रतिलकां भवती वितेने। रामाज्ञया परवती परिगृह्य राज्यम्। रामाज्ञया परवती परिगृह्य राज्यम्। रामाज्ञया परवती परिगृह्य राज्यम्। रत्नासनं रघुकुलोचितम् आश्रयन्ती। रत्नासनं रघुकुलोचितमाश्रयन्ती। रत्नासनं रघुकुलोचितमाश्रयन्ती। शुद्धां पदावनि पुनर्भवती वितेने। शुद्धां पदावनि पुनर्भवती वितेने। शुद्धां पदावनि पुनर्भवती वितेने। श्रीवत्सा शुद्धां पदावनि। शुद्धां पदावनि पुनर्भवती वितेने। स्वातन्त्र्यलेशकलुषां भरतस्य कीर्तिम्। स्वातन्त्र्यलेशकलुषां भरतस्य कीर्तिम्। स्वातन्त्र्यलेशकलुषां भरतस्य कीर्तिम्। पौलस्त्यवीरवदनस्तबकावसानात्। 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 पुष्पाणि दण्डकवनेष्वपचेतुमिच्छोः। पुष्पाणि दण्डकवनेष्वपचेतुमिच्छोः। पुष्पाणि दण्डकवनेष्वपचेतुमिच्छोः। ದಂಡಕವನೇಶು ಅಪಚೇತುಮಿಚ್ಚೋಃ ಪದ ಬಿಡಿಸಿದೆ. ಯೇಷು ಪ್ಲಸ್ ಆ ಬಂದಾಗ ಶಾಕ್ ವಾವತ್ ಬರುತ್ತೆ. ದಂಡಕವನೇಷ್ವಪಚೇತುಮಿಚ್ಚೋಃ. ರಕ್ಷಾಧುರಂ ಧೃತವತಿ ಮಣಿಪಾದುಕೆ ತ್ವಂ. ರಕ್ಷಾಧುರಂ ಧೃತವತಿ ಮಣಿಪಾದುಕೆ ತ್ವಂ. ರಕ್ಷಾಧುರಂ ಧೃತವತಿ ಮಣಿಪಾದುಕೆ ತ್ವಂ. ಮಣಿಪಾದುಕೆ, ಮಣಿ ಆದ್ಮೇಲೆ ದೀರ್ಘ ಏನಾದ್ರು ಇದ್ರೆ ತೆಗೆದಾಕಿ. ಮಣಿಪಾದುಕೆ ಇಲ್ಲ, ಮಣಿಪಾದುಕೆ ತ್ವಂ. ನೀ ಬರೋಲ್ಲ. ರಾಮಸ್ಯ ಮೈಥಿಲ ಸುತ ಸಹಿತೆ ಪ್ರಚಾರೇ. ರಾಮಸ್ಯ ಮೈಥಿಲ ಸುತ ಸಹಿತೆ ಪ್ರಚಾರೇ. ರಾಮಸ್ಯ ಮೈಥಿಲ ಸುತ ಸಹಿತೆ ಪ್ರಚಾರೇ. ಪಾದಾವನಿ ಪ್ರಚಲ ಚಾಮರ ಬೃಂದ ಮಧ್ಯೆ. ಪಾದಾವನಿ ಪ್ರಚಲ ಚಾಮರ ಬೃಂದ ಮಧ್ಯೆ. ಪಾದಾವನಿ ಪ್ರಚಲ ಚಾಮರ ಬೃಂದ ಮಧ್ಯೆ. ಭದ್ರಾಸನಾಸ್ತರಗತಾ ಭವತಿ ವಿರೇಜೆ. ಭದ್ರಾಸನಾಸ್ತರಗತಾ ಭವತಿ ವಿರೇಜೆ. ಭದ್ರಾಸನಾಸ್ತರಗತಾ ಭವತಿ ವಿರೇಜೆ. ಆಕೀರ್ಣ್ಯ ದಿವ್ಯ ಸಲಿಲೆ ಕಟಕೆ ಸುಮೇರೋಃ. ಆಕೀರ್ಣ ದಿವ್ಯ ಸಲಿಲೆ ಕಟಕೆ ಸುಮೇರೋಃ. ಆಕೀರ್ಣ ದಿವ್ಯ ಸಲಿಲೆ ಕಟಕೆ ಸುಮೇರೋಃ. अम्भोजिनीव कलहायितहंसयूथः। अम्भोजिनीव कलहायित हंसयूथः। अम्भोजनीव कलहायितहंसयूथा। मान्ये रघुद्वः पदे मणिपादुके त्वाम्। मान्ये रघुद्वः पदे मणिपादुके त्वाम्। मान्ये रघुद्वः पदे मणिपादुके त्वाम्। विन्यस्य विग्रहवतीमिव राज्यलक्ष्मीम्। विन्यस्य विग्रहवतीमिव राज्यलक्ष्मीम्। विन्यस्य विग्रहवतीमिव राज्यलक्ष्मीम्। आलोलमक्षमलयी भरतो जटावान्। आलोलमक्षबलयी भरतो जटावान्। आलोलम् अक्षवलयी भरतो जटावान्। ಹೇಳಿದೇನೋ ಚೆನ್ನಾಯ್ತು, ಆದ್ರೆ ಆಲೋಲಂ ಅಕ್ಷ ಬಿಡಿಸಿದ್ರೆ ಒಂದ್ ಪದ ಎಕ್ಸ್ಟ್ರಾ ಆಗುತ್ತೆ, ಛಂದಸ್ ಹೋಗುತ್ತೆ. ಆಲೋಲಂ ಅಕ್ಷವಲಯಿ ಆಲೋಲ ಮನಾಸಿಷೇವೆ। आलम्ब्य चामरमनन्यमनाः आलम्ब्य चामरम् अनन्यमनाशिषेवे। ಇನ್ನೂ ಅಷ್ಟೇ, ನೀವು ಪದ ಬಿಡಿಸಿದ್ರಿ. ಚಾಮರ ಮನನ್ಯ ಮನಾಸಿಷೇವೆ। आलम्ब्य चामर अनन्यमनाः ಚಾಮರ ಅನನ್ಯ ಚಾಮರ ಅನನ್ಯ ಚಾಮರ ಚಾಮರಂ ಅನನ್ಯಮನಃ। ನೀವು ಫಸ್ಟ್ ಹೇಳಿದ್ ಕರೆಕ್ಟ್ ಆಗಿತ್ತು. ಚಾಮರಂ ಅನನ್ಯ ಬಿಡಿಸಿದ್ರಿ, ಬಿಡಿಸೋದ್ ಬೇಡ ಅಂದೆ ಅಷ್ಟೇ. You got the point. ಹೌದು. ಏನು ಅಂದ್ರೆ ಒಂದ್ ಎಕ್ಸ್ಟ್ರಾ ಆಗುತ್ತೆ. ಚಾಮರಂ ಅನನ್ಯ ಅಂದ್ರೆ ಒಂದ್ ಅಕ್ಷರ ಜಾಸ್ತಿ, ಛಂದಸ್ ಹೋಗುತ್ತೆ. ಯಾವ ಯಾವ ವೃತ್ತದಲ್ಲಿ ಕೊಟ್ಟಿದ್ದಾರೋ ಅದರಲ್ಲೇ ಇರ್ಬೇಕು. ಅದಕ್ಕಾಗಿ ಆಲಂಬ್ಯ ಚಾಮರಂ ಅನನ್ಯ ಮನಃ ಶಿಶೇವೆ. ನೀವು ಬಿಡಿಸಿದ್ ಸರಿ, ತಪ್ಪಿಲ್ಲ, ಅರ್ಥಾನುಸಂಧಾನಕ್ಕಾಗುತ್ತೆ. ಆದ್ರೆ ಅದು ಏನ್ ಬಿಡಿಸಿದಾರೋ ಹಾಗೆ ಇರ್ಬೇಕು, ಛಂದೋಬದ್ಧವಾಗಿರ್ಬೇಕು. ಮುಂದಿಂದು ಪ್ರಾಪ್ತೆ ದಿವಂ ದಶರಥೆ ಭರತೆ ವಿಲಕ್ಷೇ। ಪ್ರಾಪ್ತೆ ದಿವಂ ದಶರಥೆ ಭರತೆ ವಿಲಕ್ಷ್ಯೆ। ಪ್ರಾಪ್ತೆ ದಿವಂ ದಶರಥೆ ಭರತೆ ವಿಲಕ್ಷ್ಯೆ। ಪರ್ಯಾಕುಲೇಷು ಭೃಶಮುತ್ತರ ಕೋಸಲೇಷು। ಪರ್ಯಾಕುಲೇಷು ಭೃಶಮುತ್ತರ ಕೋಸಲೇಷು। ಪರ್ಯಾಕುಲೇಷು ಭೃಶಮುತ್ತರ ಕೋಸಲೇಷು। ತ್ವಂ ಚೇದುಪೇಕ್ಷಿತವತೀ ಕೈವಾ ಭವಿಷ್ಯತಿ। ತ್ವಂ ಚೇದುಪೇಕ್ಷಿತವತೀ ಕೈವಾ ಭವಿಷ್ಯತಿ। ತ್ವಂ ಚೇತ ಉಪೇಕ್ಷಿತವತೀ ಕ ಇವ ಭವಿಷ್ಯತಿ। ಇನ್ನೊಂದ್ಸಲ ಹೇಳಿ. ತ್ವಂ ಚೇತ ಉಪೇಕ್ಷಿತವತೀ ಕ ಇವ ಭವಿಷ್ಯತಿ। ತ್ವಂ ಚೇತು ಉಪೇಕ್ಷಿತ, ಚೇದುಪೇಕ್ಷಿತ ಪದ ಒಂದು ಆಗ್ಬೇಕು. ತ್ವಂ ಚೇದುಪೇಕ್ಷಿತ, ತ್ವಂ ಚೇದುಪೇಕ್ಷಿತವತೀ ಕ ಇವ ಭವಿಷ್ಯತಿ. ಹಾಗೆ ವೇದ ಕ್ಲಾಸ್ ನಲ್ಲಿ ದ್ವಾರಕಾನಾಥ್ ಅವ್ರು ಮತ್ತೆ ಮತ್ತೆ ಅಭ್ಯಾಸ ಮಾಡ್ಕೊಂಡಿದ್ದಾರೆ. ಪದ ಎಲ್ಲೆಲ್ಲಿ ದೀರ್ಘ ಬರುತ್ತೆ ಆಕಾರ ಬಿಡಿಸಿ ಬಿಡಿಸಿ ಹೇಳ್ತಾರೆ, ಛಂದಸ್ಸು ಹೋಗುತ್ತೆ, ಅದಾಗ್ಬಾರ್ದು. ಹೇಗಿದೆಯೋ ಹಾಗೆ ಹೇಳ್ಬೇಕು. ಗೋಪಾಯಿತುಂ ಗುಹ ಸಕಸ್ಯ ವಿಭೋಃ ಪದಂ ತತ್। ಗೋಪಾಯಿತುಂ ಗುಹ ಸಕಸ್ಯ ವಿಭೋಃ ಪದಂ ತತ್। ಗೋಪಾಯಿತ ಗುಹ ಸಕಸ್ಯ ವಿಭೋಃ ಪದಂ ತತ್। ಇನ್ನೊಂದ್ಸಲ ಹೇಳಿ. ಗೋಪಾಯಿತ ಗುಹ ಸಕಸ್ಯ ವಿಭೋಃ ಇತಾನ್ ಇದೆ ಅಲ್ಲಿ, ಗೋಪಾಯಿತಾನ್. ಗೋಪಾಯಿತುಂ. ಗೋಪಾಯಿತಂ. ಗೋಪಾಯಿತುಂ ಗುಹ ಸಕಸ್ಯ. ಓಹೋ, ಗೋಪಾಯಿತಂ. ಗೋಪಾಯಿ ತಾ ಇದೆ ಇಲ್ಲಿ. ತಾ ಕೊಂಬುತು 0. ಗೋಪಾಯಿತುಂ. ಗೋಪಾಯಿತಂ ಗುಹ ಸಕಸ್ಯ ವಿಭೋಃ ಪದಂ ತತ್. ಸರಿ ಆಯ್ತು. ಮುಂದಕ್ಕೆ ನೆಕ್ಸ್ಟ್ 151 ನರಸಿಂಹ ಪ್ರಸಾದ್ ಹೇಳ್ತೀರೇನು? ನರಸಿಂಹ ಪ್ರಸಾದ್. ಹೇಳ್ತೀನಿ ಮಾಮ. ಭ್ರಾತುರ್ಯದಂಬ ವಿರಹಾತ್ ಭರತೆ ವಿಷಣ್ಣೆ। ಭ್ರಾತುರ್ಯದಂಬ ವಿರಹಾತ್ ಭರತೆ ವಿಷಣ್ಣೆ। ಭ್ರಾತುರ್ಯದಂಬ ವಿರಹಾತ್ ಭರತೆ ವಿಷಣ್ಣೆ. ಈ ಧ್ವನಿನಲ್ಲೇ ಹೇಳಿ, ಸರಿಯಾಗಿದೆ. ಬೆಳಿಗ್ಗೆ ಲೋಯರ್ ಇದ್ರಲ್ಲೇ ಗಂಟ್ಲಿಗೆ ಸಮ. ಸರಿ. ದಾಕ್ಷಿಣ್ಯಮಸ್ಥಿತವತೀ ಮಣಿಪಾದುಕೆ ತ್ವಂ. दाक्षिण्यमाश्रितवती मणिपादुके त्वम्। दाक्षिण्यमाश्रितवती मणुपादुके त्वम्। ಆಸೀದಶೇಷ ಜಗತಾಂ ಸವಣಾಮೃತಂ ತತ್. आसीदशेषजगतां श्रवणामृतं तत्। आसीदशेषगतां श्रवणामृतं तत्। ವಾಚಾಲಕಾಹಳಸಹಂ ವಿರುದಂ ತದಾ ತೇ. वाचालकाहळसहं विरुदं तदा ते। वाचालकाहळसहं विरुदं तदा ते। ರಾಜ್ಯಂ ತದಾ ದಶರಥಾದನುರಾಮತಃ ಪ್ರಾಕ್. राज्यं तदा दशरथादनुरामथ प्राक्। राज्यं तदा दशरथादनुरामतः प्राक्। ಬಿಭ್ರಾಣಯಾ ಚರಣರಕ್ಷಿಣಿ ವೀತಖೇದಂ. बिभ्राणया चरणरक्षिणिमीतखेदम्। बिभ्राणया चरणरक्षिणि वेतखेदम्। ತುಲ್ಯಾಧಿಕಾರ ಭಜನೇನ ಬಭೂವ ಧನ್ಯೋ. तुल्याधिकारभजनेन बभूव धन्यो। तुल्याधिकारभजनेन बभूव धन्यो। ವಂಶಸ್ತ್ವಯಾಂಬಮನುವಂಶ ಮಹೀಪತೀನಾಂ. वंशस्त्वयाम्भमनुवंशमहीपतीनाम्। वंशस्त्वयाम्बमनुवंशमहीपतीनाम्। ವರ್ಷಾಣಿ ತಾನಿ ವೃಷಲೋ ನ ತಪಾಂಸಿ ತೇ ತೇ. वर्षाणि तानि रुशलो न तपांसि तेऽपे। वर्षाणि तानि वृषलो न तपांसि तेऽपे। ಬಾಲೋ ನ ಕಶ್ಚಿದಪಿ ಮೃತ್ಯುವಶಂ ಜಗಾಮ. बालो न कश्चिदपि मृत्युवशं जगाम। बालो न कश्चिदपि मृत्युवशं जगाम। ರಾಜ್ಯೇ ತವಂಬ ರಘುಪುಂಗವ ಪಾದರಕ್ಷೆ. राज्ये तवाम्भ रघुपुङ्गवपादरक्षे। राज्ये तवाम्ब रघुपुङ्गवपादरक्षे। ನೈವಾಪರಂ ಪ್ರತಿವಿಧೇಯಮಭೂತ್ ಪ್ರಸಕ್ತಂ. नैवापरं प्रतिविधेयमभूत् प्रसक्तम्। नैवापरं प्रतिविधेयमभूत् प्रसक्तम्। ವೇದಾಂತ ದೇಶಿಕರು ಈ ರಾಮನ ರಾಜ್ಯಭಾರಕ್ಕೂ ಆ ಪಾದುಕ ರಾಜ್ಯಭಾರಕ್ಕೂ ಕಂಪೇರ್ ಮಾಡಿ ಹೇಳ್ತಾ ಇದ್ದಾರೆ. ವರ್ಷಾಣಿ ತಾನಿ ವೃಷಲೋ ನ ತಪಾಂಸಿ ತೇಪೆ. ಅಮ್ಮ, ನಿನ್ನ ರಾಜ್ಯದಲ್ಲಿ ನೀನು ಆಳದಷ್ಟು 14 ವರ್ಷ ಯಾವ ಚತುರ್ಥ ವರ್ಣದವನು ತಪಸ್ ಮಾಡಲಿಲ್ಲ. ಅಲ್ಲಿ ಶಂಭೂಕ ಶೂದ್ರ, ಅವನು ತಲೆ ಕೆಳಕಾಗಿ ಇದಕ್ಕೆ ತಪಸ್ ಮಾಡ್ತಾ ನಿಂತಿದ್ದ. ಅದರಿಂದ ಏನು ಅಂದ್ರೆ, ರಾಜ್ಯ ಬಾಲೋ ನ ಕಶ್ಚಿದಪಿ ಮೃತ್ಯು ವಶಂ ಜಗಾಮ. ರಾಮನ ರಾಜ್ಯದಲ್ಲಿ, ಉತ್ತರಕಾಂಡದಲ್ಲಿ ಬರೋ ಕಥೆ ಇದು. ಆ ಶಂಭೂಕನ್ ತನ್ನೆ ಅದನ್ನು ಇದರಲ್ಲೂ ಬರುತ್ತೆ. ಯಾವುದು? ಪೆರುಮಾಳ್ ತಿರುಮಲಿನಲ್ಲಿ ಶಂಭೂಕನ ವೃತ್ತ ಅಂತ. ಬಹಳಷ್ಟು ಕ್ರಿಟಿಸೈಸ್ ಮಾಡ್ತಾರೆ ಎಲ್ರು, ರಾಮ ಮಾಡಿದ ತಪ್ಪು ಅಲ್ವಾ, ಇವನು ಇದನ್ನ ಪುಷ್ಪಕ ವಿಮಾನದಲ್ಲಿ ಎಲ್ಲಾ ಕಡೆನೂ ಸುತ್ಕೊಂಬಂದ. ದಕ್ಷಿಣ ದಿಕ್ಕಿಗೆ ಹೋದಾಗ ಅಲ್ಲೊಬ್ಬ ತಪಸ್ ಮಾಡ್ತಾ ಇದ್ದ. ಕೇಳ್ದ ಇವನು, ನೀನ್ ಯಾರು, ಯಾಕೆ ಮಾಡ್ತಾ ಇದ್ದೀಯ ಅಂತ. ನಾನೊಬ್ಬ ಶೂದ್ರ, ನನ್ನ ಹೆಸರು ಶಂಭೂಕ, ನಾನು ತಲೆ ಕೆಳಕಾಗಿ ತಪಸ್ ಮಾಡ್ತಿರೋದು ಯಾಕೆ ಅಂದ್ರೆ ನಾನು ಈ ಶರೀರದೊಂದಿಗೆ ಸ್ವರ್ಗಕ್ಕೆ ಬಂದ. ರಾಮ ಕತ್ತಿ ಅಂತೇಳಿ ಅವನ ತಲೆ ಕತ್ತರಿಸ್ದ. ಕತ್ತರಿಸಿದಾಗ ಇಲ್ಲಿ ಸತ್ತೋದ ಚಿಕ್ಕ ಮಗು ಎದ್ದು ಕುಳಿತು. ಅವನ ಶರೀರವನ್ನ ಎಣ್ಣೆನಲ್ಲಿಟ್ಟು ಪ್ರೊಟೆಕ್ಟ್ ಮಾಡುವಂತ ಲಕ್ಷ್ಮಣನ್ಗೆ ಹೇಳೋಗಿದ್ದ. ಈ ರೀತಿಯ ಅನರ್ಥಗಳು, ಅದಕ್ಕೆ ಪ್ರತಿಕ್ರಿಯೆಯುವಂತಹದ್ದು ಯಾವುದು ಆಗ್ಲಿಲ್ಲ. ಅಂದ್ರೆ ರಾಮನ ರಾಜ್ಯಭಾರಕ್ಕಿಂತ ಪಾದುಕೆಯ ರಾಜ್ಯಭಾರ ಆಯ್ತಲ್ಲ, ಪಾದುಕಾರ ಇದ್ರದ್ದು, ಅದರಲ್ಲಿ ಈ ತರದ್ದು ಯಾವ್ದು ಇರಲಿಲ್ಲ ಅಂತ. ಸಮಥಿಂಗ್ ಗ್ರೇಟರ್ ದ್ಯಾನ್ ರಾಮನ ಇದಕ್ಕಿಂತ ರಾಮನ ಪಾದುಕೆಯ ರಾಜ್ಯಭಾರ ಅಂತ. ಅದಕ್ಕೆ ಒಂದೊಂದೇ ಒಂದೊಂದೇ ವೃತ್ತಾಂತಗಳನ್ನು ಕೊಡ್ತಾರೆ. ಮುಂದಕ್ಕೆ. ವಿಶ್ವಂ ತದಾಶ್ರಿತ ಪದಾಂಬುಜ ಸಂಭವಾಯಾಂ. विश्वं त्वदाश्रितपदाम्बुजसम्भवायाम्। विश्वं त्वदाश्रितपदाम्बुजसम्भवायाम्। ಯಸ್ಯಾಂ ಪ್ರತಿಷ್ಠಿತಮಿದಂ ಮಣಿಪಾದುರಕ್ಷೇ. यस्यां प्रतिष्ठितमिदं मणिपादरक्षे। यां प्रतिष्ठितमिदं मणिपादरक्षे। आसीदनन्यशरणा समये यथावत्। आसीदनन्यशरणा समये यथावत्। आसीदनन्यशरणा समये यथावत्। सापि त्वया वसुमती विहितप्रतिष्ठा। सापि त्वया वसुमती विहितप्रतिष्ठा। सापि त्वया वसुमती विहितप्रतिष्ठा। प्रायेण रामविरहव्यथिता तदानीम्। प्रायेण रामविरहव्यथिता तदानीम्। प्रायेण रामविरहव्यथिता तदानीम्। उत्सङ्गमाश्रितवती तव राज्यलक्ष्मीः। उत्सङ्गमाश्रितवती तव राज्यलक्ष्मीः। उत्सङ्गमाश्रितवती तव राज्यलक्ष्मीः। तामेव देवि ननु जीवयितुं जलार्द्राम्। तामेव देवि ननु जीवयितुं जलार्द्राम्। तामेव देवि ननु जीवयितुं जलार्द्राम्। अङ्गीचकार भवती भरतोपनीता। अङ्गीचकार भवती भरतोपनीताम्। अङ्गीचकार भवती भरतोपनीताम्। वीरव्रतप्रणयिनि प्रथमे रघूणाम्। वीरव्रतप्रणयिनि प्रथमे रघूणाम्। वीरव्रतप्रणयिनि प्रथमे रघूणाम्। प्राप्ते चिराय भरते व्रतमासिधारम्। प्राप्ते चिराय भरते व्रतमासिधारम्। प्राप्ते चिराय भरते व्रतमासिधारम्। त्यक्त्वा पदावनि तदा विविधान् विहारान्। त्यक्त्वा पदावनि तदा विविधान् विहारान्। त्यक्त्वा पदावनि तदा विविधान् विहारान्। एकासिका व्रतमपूर्वम् अपूर्वमवर्तयस्त्वम्। एकासिका व्रतमपूर्वमवर्तयस्त्वम्। एकासिका व्रतमपूर्वमवर्तयस्त्वम्। काकुत्स्थ काकुत्स्थ काकुत्स्थपादाविरह प्रतिपन्नमौनाम्। ಕಾಕುಸ್ಥಪಾದವಿರಹ ಪ್ರತಿಪನ್ನ ರಿಪೀಟ್ ಮಾಡಿದ್ದು ಕಕುತ್ ಅಂತಂದ್ರೆ ಇದಕ್ಕೆ ಹೋರಿಗೆ ಬೆನ್ನ ಮೇಲೆ ಗುಬ್ಬಿದ್ದಲ್ಲ ಅದಕ್ಕೆ ಕಕುತ್ ಅಂತ. ಕಾಕುತ್ಸ್ಥ. ಕಾಕುತ್ಸ್ಥ ಮೊದಲು ತಾ ಬರುತ್ತೆ, ತಾವತ್ತು ಮಹಾಪ್ರಾಣ. ಕಾಕುತ್ಸ್ಥ ಕಾಕುಸ್ಥ ಕಾಕುಸ್ಥ ಪಾದವಿರಹ ಕುತ್ಸ್ಥ. ಕಾಕುತ್ಸ್ಥ. ಕರೆಕ್ಟ್, ಇವಾಗ ಸರಿ ಬಂತು. ಕಾಕುತ್ಸ್ಥ ಪಾದವಿರಹ ಪ್ರತಿಪನ್ನ ಮೌನಾಂ. ಕಾಕುತ್ಸ್ಥ ಪಾದವಿರಹ ಪ್ರತಿಪನ್ನ ಮೌನಾಂ. ನಿಷ್ಪಂದತಾಮುಪಗತಾಂ ಮಣಿಪಾದರಕ್ಷೇ. ನಿಷ್ಪಂದತಾಮುಪಗತಾಂ ಮಣಿಪಾದರಕ್ಷೇ. ನಿಷ್ಪಂದತಾಮುಪಗತಾಂ ಮಣಿಪಾದರಕ್ಷೇ. ಆಶ್ವಾಸಯನ್ನಿವ ಮುಹುರ್ಭರತಸ್ತದಾನೀಂ. ಆಶ್ವಾಸಯನ್ನಿವ ಮುಹುರ್ಭರತಸ್ತದಾನೀಂ. ಆಶ್ವಾಸಯನ್ನಿವ ಮುಹುರ್ಭರತಸ್ತದಾನೀಂ. ಶೀತೈರವೀಜಯತ ಚಾಮರಮಾರುತೈಸ್ತ್ವಾಂ. ಶೀತೈರವೀಜಯತ ಚಾಮರಮಾರುತೈಸ್ತ್ವಾಂ. ಶೀತೈರವೀಜಯತ ಚಾಮರಮಾರುತೈಸ್ತ್ವಾಂ. ಯತ್ರ ಕ್ವಚಿತ್ ವಿಹರತೋಪಿ ಪದಾರವಿಂದಂ. ಯತ್ರ ಕ್ವಚಿತ್ ವಿಹರತೋಪಿ ಪದಾರವಿಂದಂ. ಯತ್ರ ಕ್ವಚಿತ್ ವಿಹರತೋಪಿ ಪದಾರವಿಂದಂ. ರಕ್ಷ್ಯಂ ಮಯಾ ರಘುಪತೇರಿತಿ ಭಾವಯಂತ್ಯಾ. ರಕ್ಷ್ಯಂ ಮಯಾ ರಘುಪತೇರಿತಿ ಭಾವಯಂತ್ಯಾ. ರಕ್ಷ್ಯಂ ಮಯಾ ರಘುಪತೇರಿತಿ ಭಾವಯಂತ್ಯಾ. ನಿಶ್ಶೇಷಮೇವ ಸಹಸಾ ಮಣಿಪಾದರಕ್ಷೇ. ನಿಶ್ಶೇಷಮೇವ ಸಹಸಾ ಮಣಿಪಾದರಕ್ಷೇ. ನಿಶ್ಶೇಷಮೇವ ಸಹಸಾ ಮಣಿಪಾದರಕ್ಷೇ. ನಿಷ್ಕಂಟಕಂ ಜಗದಿದಂ ವಿದಧೇ ಭವತ್ಯಾ. निष्कण्टकं जगदिदं विदधे भवत्या। निष्कण्टकं जगदिदं विदधे भवत्या। रामं त्वया विरहितं भरतं च तेन। रामं त्वया विरहितं भरतं च तेन। रामं त्वया विरहितं भरतं च तेन। त्रातुं पदावनि तदा यदभूत् प्रतीतम्। त्रातुं पदावनि तदा यदभूत् प्रतीतम्। त्रातुं पदावनि तदा यदभूत् प्रतीतम्। रामानुजस्य तव चाम्ब जगत्समस्तम्। रामानुजस्य तव चाम्भु जगत्समस्तम्। रामानुजस्य तव चाम्ब जगत्समस्तम्। जागर्ति तेन खलु जागरणव्रतेन। जागर्ति तेन खलु जागरणव्रतेन। जागर्ति तेन खलु जागरणव्रतेन। अन्तःपुरे परिजनैः समयोपयातैः। अन्तःपुरे परिजनैः समयोपयातैः। अन्तःपुरे परिजनैः समयोपयातैः। अभ्यर्चिता भवसि या विनयोपपन्नैः। अभ्यर्चिता भवसि या विनयोपपन्नैः। अभ्यर्चिता भवसि या विनयोपपन्नैः। सा कोसलेश्वर पदावनि भूपतीनाम्। सा कोसलेश्वर पदावनि भूपतीनाम्। सा कोसलेश्वर पदावनि भूपतीनाम्। संघट्टनं मकुटपङ्क्तिभिरन्वभूस्त्वम्। संघट्टनं मकुटपङ्क्तिभिरन्वभूस्त्वम्। संघट्टनं ಮಕುಟಪಂಕ್ತಿಭಿರನ್ವಭೂಸ್ತ್ವಂ. 160 ಇನ್ನು ಹೇಳೋಣ ಇಲ್ಲ ನಿಲ್ಸಿ ನೋಡುವ ಅಂದ್ರೆ ಇನ್ನೊಂದು 5 ನಿಮಿಷ ಜಾಸ್ತಿ ಆಗತ್ತೆ, ಆಗ್ಬೋದಾ? ಸರಿ. 161. ಪ್ರಾಪ್ಯಾಧಿಕಾರಮುಚಿತಂ ಭುವನಸ್ಯ ಗುಪ್ತ್ಯೈ. ಪ್ರಾಪ್ಯಾಧಿಕಾರಮುಚಿತಂ ಭುವನಸ್ಯ ಗುಪ್ತ್ಯೈ. ಪ್ರಾಪ್ಯಾಧಿಕಾರಮುಚಿತಂ ಭುವನಸ್ಯ ಗುಪ್ತ್ಯೈ. ಭದ್ರಾಸನಂ ಭರತವಂದಿತಮಾಶ್ರಯಂತ್ಯಾ. ಭದ್ರಾಸನಂ ಭರತವಂದಿತಮಾಶ್ರಯಂತ್ಯಾ. ಭದ್ರಾಸನಂ ಭರತವಂದಿತಮಾಶ್ರಯಂತ್ಯಾ. ಮಧ್ಯೇವತೀರ್ಣಮಿವ ಮಾಧವ ಪಾದರಕ್ಷೇ. ಮಧ್ಯೇವತೀರ್ಣಮಿವ ಮಾಧವ ಪಾದರಕ್ಷೇ. ಮಧ್ಯೇವತೀರ್ಣಮಿವ ಮಾಧವ ಪಾದರಕ್ಷೇ. ಮಾತಸ್ತ್ವಯಾಪಿ ಮನುವಂಶ ಮಹೀಪತೀನಾಂ. ಮಾತಸ್ತ್ವಯಾಪಿ ಮನುವಂಶ ಮಹೀಪತೀನಾಂ. ಮಾತಸ್ತ್ವಯಾಪಿ ಮನುವಂಶ ಮಹೀಪತೀನಾಂ. ರಾಜಾಸನೇ ರಘುಕುಲೋದ್ವಹ ಪಾದರಕ್ಷೇ. ರಾಜಾಸನೇ ರಘುಕುಲೋದ್ವಹ ಪಾದರಕ್ಷೇ. ರಾಜಾಸನೇ ರಘುಕುಲೋದ್ವಹ ಪಾದರಕ್ಷೇ. ನೀರಾಜನಂ ಸಮಭವತ್ ಸಮಯೋಚಿತಂ ತೇ. ನೀರಾಜನಂ ಸಮಭವತ್ ಸಮಯೋಚಿತಂ ತೇ. ನೀರಾಜನಂ ಸಮಭವತ್ ಸಮಯೋಚಿತಂ ತೇ. ಶ್ಲಾಘಾವಶೇನ ಬಹುಶಃ ಪರಿಘೂರ್ಣಿತಾಭಿಃ. ಶ್ಲಾಘಾವಶೇನ ಬಹುಶಃ ಪರಿಘೂರ್ಣಿತಾಭಿಃ. ಶ್ಲಾಘಾವಶೇನ ಬಹುಶಃ ಪರಿಘೂರ್ಣಿತಾಭಿಃ. ಸಾಮಂತಮೌಳಿಮಣಿಮಂಗಳದೀಪಿಕಾಭಿಃ. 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 ಪೃಥ್ವೀಪತೀನಾಂ ಯುಗಪತ್ ಕಿರೀಟಾಃ. ಪೃಥ್ವೀಪತೀನಾಂ ಯುಗಪತ್ ಕಿರೀಟಾಃ. ಪೃಥ್ವೀಪತೀನಾಂ ಯುಗಪತ್ ಕಿರೀಟಾಃ. ಪ್ರತ್ಯರ್ಥಿನಾಂ ಪ್ರಾಣಿತುಮರ್ಥಿನಾಂ ಚ. ಪ್ರತ್ಯರ್ಥಿನಾಂ ಪ್ರಾಣಿತುಮರ್ಥಿನಾಂ ಚ. ಪ್ರತ್ಯರ್ಥಿನಾಂ ಪ್ರಾಣಿತುಮರ್ಥಿನಾಂ ಚ. ನೀನೇನ್ ಹೇಳಿದೆ ಜಗನ್ನಾಥ, ಒಂದ್ಸಲ ರಿಪೀಟ್ ಮಾಡು. ಪ್ರತ್ಯರ್ಥಿನಾಂ ಪ್ರಾಣಿತುಮರ್ಥಿನಾಂ ಚ. ಪ್ರಾಣಿತು ಪ್ರಾಣಿಯಿತು ಅಂತ ಬಿಡಿಸ್ಬಾರ್ದು ಅಷ್ಟೇ. ಪ್ರಾಣಿತು. ರಾಘವ ಪಾದರಕ್ಷೇ. प्रापुस्तदा राघवपादरक्षे। प्रापुस्तदा राघवपादरक्षे। त्वदीयमास्थानिकपादपीठम्। त्वदीयमास्थानिकपादपीठम्। त्वदेयमास्थानिकपादपीठम्। ಇಲ್ಲಿ ಭದ್ರಪಾದಪೀಠಂ ಅಂತ ಹಾಕಿದ್ದಾರೆ. ಪಾದರಕ್ಷೆ। ಪ್ರಣಮ್ಯ ರಂಗೇಶ್ವರ ಪಾದರಕ್ಷೆ। प्रणम्य रङ्गेश्वर पादरक्षे। दूरोपनीतैरुपदाविशेषैः। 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 सभाजयन्ति स्म तदा सभायाम्। सभाजयन्ति स्म तदा सभायाम्। सभाजयन्ति स्म तदा सभायाम्। उच्चैस्तराम् उत्तरकोसलास्त्वाम्। उच्चैस्तराम् उत्तरकोसलास्त्वाम्। उच्चैस्तरामुत्तरकोसलास्त्वाम्। अपावृतद्वारमयन्त्रिताश्वम्। अपावृतद्वारमयन्त्रिताश्वम्। अपावृतद्वारम् अयन्ताश्वम्। रङ्गेशपादावनि पूर्वमासीत्। रङ्गेश पादावनि पूर्वमासीत्। केशपादावनि पूर्वमासीत्। मया यदृच्छा सुखसुप्तपान्थम्। त्वया यदृच्छा सुखसुप्तपान्थम्। त्वया यदृच्छा सुखसुप्तपान्थम्। रामे वनस्थेऽपि पदं रघूणाम्। रामे वनस्थेऽपि पदं रघूणाम्। रामे वनस्थेऽपि पदं रघूणाम्। अनन्यभक्तिर्मणिपादुके त्वाम्। अनन्यभक्तिर्मणिपादुके त्वाम्। अनन्यभक्तिर्मणिपादुके त्वाम्। अभ्यर्चयन् दाशरथिर्द्वितीयः। अभ्यर्चयन् दाशरथिर्द्वितीयः। अभ्यर्चयन् दाशरथिर्द्वितीयः। विकल्प्यमानः प्रथमेन कीर्त्या। विकल्प्यमानः प्रथमेन कीर्त्या। विकल्प्यमानः प्रथमेन कीर्त्या। वन्द्यः स्वयं व्योम सदां बभूव। वन्द्यः स्वयं व्योम सदां बभूव। वन्द्यः स्वयं व्योम सदां बभूव। अरण्ययोग्यं पदमस्पृशन्ति। अरण्ययोग्यं पदमस्पृशन्ति। अरण्ययोग्यं पदमस्पृशन्ति। रामस्य राजार्हपदे निविष्टा। रामस्य राजार्हपदे निविष्टा। रामस्य राजार्हपदे निविष्टा। मस्तान नित्यासिकया निरास्तः। आस्थान नित्यासिकया निरास्थः। आस्थान नित्यासिकया निरास्थः। स्वर्गौकसां स्वैरगतेर्विघातम्। स्वर्गौकसां स्वैरगतेर्विघातम्। स्वर्गौकसां स्वैरगतेर्विघातम्। राजासने चेद्भवती निषण्णा। राजासने चेद्भवती निषण्णा। राजासने चेद्भवती निषण्णा। रङ्गेश पादावनि तन्न चित्रम्। रङ्गेश पादावनि तन्न चित्रम्। रङ्गेश पादावनि तन्न चित्रम्। यत्राधिरूढाः क्रमशः पुरा त्वाम्। यत्राधिरूढाः क्रमशः पुरा त्वाम्। यत्राधिरूढाः क्रमशः पुरा त्वाम्। उत्तंसयन्ते रघुसार्वभौमाः। उत्तंसयन्ते रघुसार्वभौमाः। उत्तंसयन्ते रघुसार्वभौमाः। भद्रासनं चेत् परिवृत्तमासीत्। भद्रासनं चेत् परिवृत्तमासीत्। पद्मासनं चेत् परिवृत्तमासीत्। देवी क्षणं दक्षिणतो मुखन्ते। देवी क्षणं दक्षिणतो मुखं ते। देवि क्षणं दक्षिणतो मुखं ते। कथं भवेत् काञ्चन पादरक्षे। कथं भवेत् काञ्चन पादरक्षे। कथं भवेत् काञ्चन पादरक्षे। रामस्य रक्षो मृगया विहारः। रामस्य रक्षो मृगया विहारः। रामस्य रक्षो मृगया विहारः। यावत्त्वया राघव पादरक्षे। यावत्त्वया राघव पादरक्षे। यावत्त्वया राघव पादरक्षे। जिगीषिता राक्षसराजधानी। जिगीषिता राक्षसराजधानी। जिगीषिता राक्षसराजधानी। मालेवता वल्लुलिता मदान्धैः। मालेवता वल्लुलिता मदान्धैः। मालेवता वल्लुलिता मदान्धैः। उद्यानशाखा मृगयूथपैस्ते। उद्यानशाखा मृगयूथपैस्ते। ಉದ್ಯಾನಶಾಖಾ ಮೃಗಯೂಥಪೈಸ್ತೆ. 170 ಈ ಜಾಗದಲ್ಲಿ ನಿಲ್ಸ್ಕೊಂಡಿರೋಣ. ಶ್ರೀ ರಂಗನಾಥ ದಿವ್ಯಮಣಿ ಪಾದುಕಾಭ್ಯಾಂ ನಮಃ. ಕವಿತಾರ್ಕಿಕ ಸಿಂಹಾಯ ಕಲ್ಯಾಣಾಯ ಕಲ್ಯಾಣ ಗುಣಶಾಲಿನಿ ಶ್ರೀಮತೆ ವೆಂಕಟೇಶಾಯ ವೇದಾಂತ ಗುರುವೇ ನಮಃ. ಪಾದಿದ್ವಿಪಶಿರೋಭಂಗ ಪಂಚಾಂಗ ಪರಾಕ್ರಮಃ ಶ್ರೀಮಾನ್ ವೆಂಕಟನಾಥಾರ್ಯ ವಿಜಯತಾಂ ಭುವಿ. ಶ್ರೀಮತೆ ನಿಗಮಾಂತ ಮಹಾದೇಶಿಕಾಯ ನಮಃ. ನಮಃ.